कलशस्थापनमन्त्राः तत्रादौ पृथिवी स्पर्शमन्त्रः ॐ भूरसि भूमिरस्यदितिरसि विश्वधाया विश्वस्य भुवनस्य धर्त्री पृथिवीं यच्छ पृथिवीं दृग्गुंह पृथिवीं माहिगुंसीः धान्यप्रक्षेपणमन्त्रः धान्यमसि धिनुहि देवान् प्राणायत्वो दानायत्वाभ्यानायत्वा दीर्घामनुप्रसितिमायुखे धान् देवो वाह सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिद्रेण पाणिना चक्षुखे त्वा महीनां पयोसि कलशस्थापनमन्त्रः आजिघ्रकलशं महिजात्वा विशन्त्विन्दवाः पुनरुर्जानिवर्तस्वसानाः सहस्रन्धुक्ष्वोरुधारापयस्वती पुनर्मा विशताद्रयिः जलप्रक्षेपणमन्त्रः वरुणस्योत्तम्भनमसि वरुणस्य स्कम्भसर्जनीस्थो वरुणस्य रेतसदन्यसि वरुणस्य रेतसदनमसि वरुणस्य रेतसदनमासीद फलमन्त्रः जाहा फलिनीर्जा अफला अपुष्पाजाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वग्गुंहसाः पञ्चरत्नमन्त्रः परिवाजपतिः कविरग्निरेहव्यान्यक्रमीत दधद्रत्नानि दाशुखे हिरण्यमन्त्रः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुते माङ्कस्मै देवाय हविखाभिधेम गन्धमन्त्रः त्वाङ्गन्धर्वा अखनौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्ष्मादमुच्यत ओखधीमन्त्रः जा ओखधीः पूर्वा जाता देवेभ्यस्त्रियुगं पुरा मनैनु बभ्रूणामहग्गुंशतन्धामानि सप्त च मृत्तिकामन्त्रः स्योना पृथिविनो भवानृक्षरानिवेशनी यच्छानाः शर्म सप्रथाः दूर्वामन्त्रः काण्डात् काण्डात् प्ररोहन्ति परुखाः परुखस्परि एवानो दूर्भे प्रतनुसहस्रेण शतेन च पञ्चपल्लवमन्त्रः अश्वत्थेवो निखदनं पर्णेवो वसति खरेताम् गोभाज इत्किलासथ जत्सनवथ पूरुखम् धान्यपूर्णमन्त्रः पूर्णादर्भिपरापत सुपूर्णा पुनरापत बसनेव विकरीणावहा इखमूर्जग्गुंशतक्रतो आवाहनमन्त्रः तत्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते जजमानो हविर्भिः
अहेडमानो अब्बरुणे हबोध्युरुषग्गुं समान आयुः प्रमोखीः पुण्याः वाचनमन्त्राः सविता त्वा सवानाग्गुं सुवतामग्निर्गृहपतिनाग्गुं सोमो वनस्पतीनाम् बृहस्पतिर्वाच इन्द्रो ज्यैष्ठ्याय रुद्राः पशुभ्यो मित्राः सत्यो अब्बरुणो धर्मपतीनाम् न तद्रक्षाग्गुंसि न पिशाचास्तरन्ति देवानामोजाः प्रथमजगुंश्चेतत् जो बिभर्ति दाक्षायणग्गुं हिरण्यग्गुं स देवेखु कृणुते दीर्घमायुः समनुख्येखु कृणुते दीर्घमायुः उच्चाते जातमन्धसो दिवि सद्भूम्या ददे उग्रग्गुं शर्म महिश्रवाः पुनन्तु मा देवजनाः पुनन्तु मनसा धियाः पुनन्तु विश्वा भूतानि जातवेदाः पुनीहि माम् जथे मां वाचं कल्याणीमावदानि जनेभ्यः ब्रह्मराजन्याभ्याग्गुशूद्राय चार्जाय च स्वाय चारणाय च प्रियो देवानां दक्षिणायै दातुरिह भूया समयं मे कामः समृद्ध्यतामुपमादो नमतु सत्रस्य रिद्धिरस्य गन्मज्ज्योतिरमृता अभूम दिवं पृथिव्या अद्यारुहामा विदाम देवान् स्वर्ज्योतिः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाणामुम इखाण सर्वलोकम् इखाण षोडश मातृका मंत्राः तत्रादौ गौरी मंत्रः ओम शर्मास्य वधूतग्गुं रक्षो वधूता अरातयोदित्यास्त्वगसि प्रतित्वादितिर्वेत्तु अद्रिरसिब्बानस्पत्योग्रावासि पृथु बुध्नाः प्रतित्वादित्यास्त्वगवेत्तु पद्मामन्त्रः पावकानः सरस्वती बाजेभिर्बाजिनीवती जज्ञं वष्टुधिया वसुः शचीमन्त्रः निवेशनः संगमनोऽवसूनां विश्वारूपाभिचष्टे शचीभिः देव इव सविता सत्यधर्मेन्द्रो नतस्थौ समरे पथीनाम् मेधामन्त्रः मेधां मे वरुणो ददातु मेधामग्निः प्रजापतिः मेधामिन्द्रश्च वायुश्च मेधान्धाता ददातु मे स्वाहा सावित्री मंत्रः
सविता त्वा सवानाग्गुंसुवतामग्निर्गृहपतीनाग्गुं सोमो वनस्पतीनां बृहस्पतिर्वाच इन्द्रो ज्येष्ठ्याय रुद्राः पशुभ्यो मित्राः सत्यो वरुणो धर्मपतीनां विजयामन्त्रः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा अम्बे अम्बिकेऽम्बालिकेन मानयति कश्चन सस्त्यश्वकाः सुभद्रिकां कां पीलवासिनीम् जयामन्त्रः बह्वीनां पिता बहुरस्य पुत्रश्चिश्चाकृणोति समनावगत्य इखुधिः शङ्काः प्रेतनाश्च सर्वाः पृष्ठे निनद्धो जयति प्रसूताः देवसेनामन्त्रः इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञाः पुर एतु सोमाः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रम् स्वधामन्त्रः ॐ पितृभ्यः स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायिभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायिभ्यः स्वधा नमः अक्षन् पितरो मीमदन्त पितरोति तृपन्त पितराः पितराः शुन्धध्वम् स्वाहा मन्त्रः स्वाहा प्राणेभ्यः साधिपतिकेभ्यः पृथिव्यै स्वाहाग्नये स्वाहान्तरिक्षाय स्वाहा वायवे स्वाहा दिवे स्वाहा सूर्याय स्वाहा मातृमन्त्रः अनाधृष्टा पुरस्तादग्नेराधिपत्य आयुर्मेदाः पुत्रवती दक्षिणत इन्द्रस्याधिपत्ये प्रजां मेदाः सुखदा पश्चाद्देवस्य सवितुराधिपत्ये चक्षुर्मेदा आश्रुतिरुत्तरतो धातुराधिपत्ये रायस्पोखं मेदाः बिधृतिरुपरिष्टाद् बृहस्पतेराधिपत्य ओजो मेदा विश्वाभ्यो मानाष्ट्राभ्यस्पाहि मनोरश्वासि लोकमातृमन्त्रः ॐ रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे क्षितञ्च मेऽन्नञ्च मे क्षुच्च मे जज्ञेन कल्पन्ताम् धृतिमन्त्रः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जजत्राः स्थिरैरङ्गैस्तुष्टुवाग्मुंसस्तनूभिर्व्यशेमहि देवहितं जदायुः पुष्टिमन्त्रः अङ्गान्यात्मन्भिखजातदश्विनात्मानमङ्गैः सम धात्सरस्वती इन्द्रस्य रूपगुंशतमानमायुश्चन्द्रेण ज्योतिरमृतं दधानाः तुष्टिमन्त्रः
जातवेदसे सुनवाम सोममराति यतो निदहाति वेदाः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यगनिः कुलदेवता मन्त्रः पशोः पवित्रमसि शतधारं पशोः पवित्रमसि सहस्रधारम् देवस्त्वा सविता पुनातु वसोः पवित्रेण शतधारेण सुप्वा कामधुक्षाः नवग्रहमन्त्राः तत्रादौ सूर्यमन्त्रः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सवितारथेना देवो जाति भुवनानि पश्यन् चन्द्रमन्त्रः ॐ इमं देवा असपत्नग्ं सुवध्वं महते क्षत्राय महते ज्यैष्ठ्याय महते जानराज्यायेन्द्रस्येन्द्रियाय इमममुख्यपुत्रममुख्यै पुत्रमस्यै विष एकवो मीराजा सोमोऽस्माकं ब्राह्मणानाग्मुराजा भौममन्त्रः ॐ अग्निर्मूर्धा दिवाः ककुत्पतिः पृथिव्या अयम् अपाग्मुरेताग्मुषि जिन्वति बुधमन्त्रः ॐ उद्बुध्यस्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सग्गुं सृजेथामयं च अस्मिन् सदस्थे अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदत बृहस्पतिमन्त्रः ॐ बृहस्पते अतियदर्जो अरेहाद्युमद्विभाति क्रतुमज्जनेखु जद्दीदयच्छवस रेतप्रजात तदस्मासु द्रविणन्धेहि चित्रम् शुक्रमन्त्रः अन्नात् परिसृतो रसं ब्रह्मणाव्यपिबत्क्षत्रं पयाः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्ं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु शनैश्चरमन्त्रः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शञ्जोरभिस्रवन्तु नाः राहुमन्त्रः कयानश्चित्र आभुवदूती सदा वृधाः सखा कयाशचिष्ठया वृता केतुमन्त्रः केतुं कृण्वन्न केतवेपेशो मर्जा अपेशसे समुखद्भिरजायथाः नवग्रहाधिदेवतामन्त्राः तत्रादौ ईश्वरमन्त्रः त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् उमामन्त्रः श्रीश्च ते लक्ष्मीश्च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाणामुम्म इखाण सर्वलोकम् इखाण स्कन्दमन्त्रः जदक्रन्दाः प्रथमं जायमान उदयन् समुद्रादुत वा पुरीखात् श्येनस्य पक्षा हरिणस्य बाहु उपस्तुत्यं महि जातन्ते अर्बन् विष्णुमन्त्रः
विष्णोरराटमसि विष्णोः श्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ब्रह्मणो मन्त्रौ आब्रह्मन् ब्राह्मणो अब्रह्मवर्चसी जायतामाराष्ट्रे राजन्यः शूर इखव्योतिव्याधीमहारथो जायतान् दोग्ध्रीधेनुर्बोढा नड्वानाशुः सप्तिः पुरन्धिर्जोखा जिष्णुरथेष्ठाः सभेयो जुवास्य जजमानस्य वीरो जायतान्निकामे निकामेनाः पर्जन्यो अब्बरेखतु फलवत्यो न ओखधयाः पच्यन्ताञ्जोगक्षेमो नः कल्पताम् ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचोऽब्बेन आवाह स बुद्ध्या उपमा अस्यविष्ठाः सतश्च जोनिम सतश्च विवाह इन्द्रमन्त्रौ सजोखा इन्द्रसगणो मरुद्भिः सोमं पिबवृत्रः शूरविद्वान् जहि शत्रूरपमृधोऽनुदस्वाथा भयं कृणुहि विश्वतो नः त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं शूरमिन्द्रम् भयामि शक्रं पुरुहूतमिन्द्रग्स्वस्ति नो मघवाधात्विन्द्रः यममन्त्रः जमायत्वा मखायत्वा सूर्यस्य त्वा तपसे देवस्त्वा सविता मध्वानक्तु पृथिव्याः सगुंस्पृशस्पाहि अर्चिरसि शोचिरसि तपोसि कालमन्त्रः कारेखिरसि समुद्रस्य त्वा क्षित्या उन्नयामि समापो अद्भिरग्मत समोखधीभिरोखधीः चित्रगुप्तमन्त्रः चित्रावसो स्वस्ति ते पारमशीय प्रत्यधिदेवतामन्त्राः तत्रादौ अग्निमन्त्रः ॐ अग्निन्दूतं पुरोदधे हव्यवाहमुपब्रुवे देवां आसादयादिह अपां स्थापनमन्त्रः अप्स्वन्तरमृतमप्सुभे खजमपामुत प्रशस्तिक्वशवा भवतब्बाजिनाः देवीरापोजो व ऊर्मिः प्रतुर्तिः ककुन्मान्वाजसास्तेनायं वाजगुंसेत पृथिवीमन्त्रः स्योना पृथिविनो भवानृक्षरानिवेशनी जच्छानः शर्म सप्रथाः विष्णुमन्त्रः इदं विष्णुर्विचक्रमेत्रेधानि दधे पदम् समूढमस्य पाग्गुंसुरे स्वाहा इन्द्रमन्त्रः त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं शूरमिन्द्रम् भयामि शक्रं पुरुहूतमिन्द्रग्स्वस्ति नो मघवाधात्विन्द्रः इन्द्राणीमन्त्रः अदित्यैरास्नासीन्द्राण्या उष्णीखाः
उखासि घर्माय दीख्व प्रजापतिमन्त्रः प्रजापतेन त्वदेतान्यन्यो विश्वारूपाणि परिता बभूव जत्कामास्ते जुहुमस्तन्नो अस्तुभ्यग्स्याम पतयोरयीणाम् सर्पमन्त्रः नमोऽस्तु सर्पेभ्यो जे के च पृथिवीमनु जे अंतरिक्षे जे दिवि तेभ्यः सर्पेभ्यो नमः पंचदेवता मंत्राः तत्रादौ गणपतिमन्त्रः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे बसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् दुर्गा मंत्रः अम्बे अम्बिकेऽम्बालिकेन मानयति कश्चन सस्त्यश्वकाः सुभद्रिकां पीलवासिनीम् वायुमन्त्रः वातो वा मनो वा गन्धर्वाः सप्तविंशतिः ते अग्रेष्वमयुञ्जंस्ते अस्मिञ्जवमादधुः आकाशमन्त्रौ ऊर्ध्वा अस्य समिधो भवन्त्यूर्ध्वा शुक्राशोचिगुं ख्यग्नेः द्युमत्तमा सुप्रतीकस्य सूनोः घृतं घृतपावानाः पिबतब्बसाम्बसा पावानाः पिबतान्तरिक्षस्य हविरसि स्वाहा दिशाः प्रदिश आदिशो अभ्यदिश उद्दिशो दिग्भ्यः स्वाहा अश्विनी कुमार मंत्रः जावांकशा मधुमत्यश्विना सूनृतावती तया यज्ञं मिमिक्षतम् वास्तोष्पतिमन्त्रः ॐ वास्तोःपते प्रतिजानी झस्मान् स्वावेशो अनमीवो भवानः जत्वेमहे प्रतितन्नो जुखस्वशन्नो भवद्विपदे शञ्चतुःपदे क्षेत्राधिपतिमन्त्रः न हि स्पशमविदन्नन्यमस्माद्वैश्वानरात् पुर एतारमग्नेः एमेनमवृधन्नमृता अमर्त्यं वैश्वानरं क्षैत्रजित्याय देवाः दिक्पालमन्त्राः तत्रादौ इन्द्रमन्त्रः त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं शूरमिन्द्रम् भयामि शक्रं पुरुहूतमिन्द्रगुं स्वस्ति नो मघवाधात्विन्द्रः अग्निमन्त्रः त्वन्नो अग्ने तव देव पायुभिर्मघो नो रक्षतन्वश्चबन्द्य त्रातातोकस्य तनये गवामस्य निमे खग्गुं रक्षमा नस्तवव्रते यममन्त्रः असिजमो अस्या द्वितीयो अर्बन्न सित्रितो गुह्येन व्रतेन असि सोमेन समयाविपृक्त आहुस्ते त्रीणि दिवि बन्धनानि निरृतिमन्त्रः असुन्वन्तमयजमानमिक्षस्ते नस्येत्यामन्विहितस्करस्य
अन्यमस्मदिच्छसात इत्या नमो देवी निर्रेते तुभ्यमस्तु वरुणमन्त्रः इमं मे वरुणश्रुधी हवमद्या च मृडय त्वामवस्युराचके वायुमन्त्रः आनो नियुद्भिः शतिनीभिरध्वरग्गुं सहस्रिणीभिरूपयाहि यज्ञम् वायो अस्मिन् सवने मादयस्वजूयं पात स्वस्तिभिः सदा नः कुबेरमन्त्रः वयग्गुं सोमव्रते तव मनस्तनूखुबिभ्रताः प्रजावन्ताः सचेमहि शिवमन्त्रः तमीशानं जगतस्थस्थु खस्पतिं धियं जिन्वमवसेहुमहे वयम् ऊखानो जथाभ्येदसामसद्वृधे रक्षिता पायुरदब्धाः स्वस्तये ब्रह्ममन्त्रः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमताः सुरुचोऽव्येन आवाह स बुद्ध्या उपमा अस्यभिष्ठाः सतश्च जोनिमसतश्च विवाह अनन्तमन्त्रः स्योना पृथिविनो भवानृक्षरानिवेशनी जच्छानाः शर्म सप्रथाः दश दिक्पालेभ्य एकतन्त्रेण बलिदानमन्त्रः प्राच्यै दिशे स्वाहार्वाच्यै दिशे स्वाहा दक्षिणायै दिशे स्वाहार्वाच्यै दिशे स्वाहा प्रतीच्यै दिशे स्वाहार्वाच्यै दिशे स्वाहोदीच्यै दिशे स्वाहार्वाच्यै दिशे स्वाहोर्ध्वायै दिशे स्वाहार्वाच्यै दिशे स्वाहार्वाच्यै दिशे स्वाहार्वाच्यै दिशे स्वाहा सूर्यादिभ्य एकतन्त्रेण बलिदानमन्त्रः ग्रहा ऊर्जाहुतयोऽभ्यन्तोऽभिप्रायमतिम् तेखां विषप्रियाणां बोहमिखमूर्जग्गुं समग्रभमुपयाम गृहीतोऽसीन्द्राय त्वा जुष्टं गृह्णाम्येखतेजो निरिन्द्राय त्वा जुष्टतमम् क्षेत्रपालमन्त्रः न हि स्पशमविदन्नन्यमस्माद्वैश्वानरात् पुर एतारमग्नेः एमेनमवृधन्नमृता अमर्त्यं वैश्वानरं क्षैत्रजित्याय देवाः बलिनिस्सारणमन्त्रः हिंकाराय स्वाहा हिंकृताय स्वाहा क्रन्दते स्वाहा वक्रन्दाय स्वाहा प्रोथते स्वाहा प्रप्रोथाय स्वाहा गन्धाय स्वाहा घ्राताय स्वाहा निविष्टाय स्वाहोपविष्टाय स्वाहा संदिताय स्वाहा वल्गते स्वाहा सीनाय स्वाहा शयानाय स्वाहा स्वपते स्वाहा जाग्रते स्वाहा कूजते स्वाहा प्रबुद्धाय स्वाहा विजृम्भमाणाय स्वाहा विचृताय स्वाहा सगुहानाय स्वाहोपस्थिताय स्वाहा यनाय स्वाहा प्रायणाय स्वाहा
अग्नेर्ध्यानमन्त्रः चत्वारि श्रेङ्गात्रयो अस्य पादाद्वे शीरेखे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवीति महो देवो मर्त्यां आविवेश अष्टाहुतिमन्त्राः त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो अवयासि सिष्ठाः चजिष्ठो बह्नितमहाशोषुचानो अविश्वाद्वे खाग्गुसिप्रमु मुग्ध्यस्मत सत्वन्नो अग्ने वमो भवोति नेदिष्ठो अस्या उखसोऽव्युष्टौ अवयक्ष्वणो वरुणगुरराणो अव्वीहि मृडीकग्गु सुहवो न एधि इमं मे वरुण श्रुधि हवमद्या च मृडय त्वामवस्युराचके तत्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते जजमानो हविर्भिः अहेडमानो अवरुणे हवोऽध्युरुषग्गु समान आयुः प्रमोखीः अयाश्चाग्नेस्य नभिषष्टिपाश्च सत्यमित्वमया असि अयानो यज्ञं वहास्ययानो देहि भेकजग्गु स्वाहा जेते शतं वरुणजे सहस्रञ्जज्ञियाः पाशा वितता महान्तः तेभिर्नो अद्य सवितोत विष्णुर्विशवे मुञ्चन्तु मरुतस्वर्काः ॐ उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमघुश्रथाय अथाव्ययमादित्यव्रते तवानागसो अदितये स्याम भवतन्नाः समनसौ सचेतसावरेपसौ मा जज्ञगुं हिग्गुं शिष्टं मा जज्ञपतिञ्जातवेदसौ शिवौ भवतमद्यनाः पूर्णाहुतिमन्त्राः समुद्रादूर्मिर्मधुमां उदारदुपाग्गुषुना सममृतत्वमानट घृतस्य नाम गुह्यञ्जदस्ति जिह्वा देवान ममृतस्य नाभिः वयन्नाम प्रब्रवामा घृतस्यास्मिन्यग्ने धारयामा नमोभिः उपब्रह्मा शृण्वक्षस्य मानं चतुः श्रेङ्गो वमीद्गौर एतत् चत्वारि श्रेङ्गात्रयो अस्य पादाद्वे शीरेखे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवीति महो देवो मर्त्यां आविवेश त्रिधा हितं पणिभिर्गुह्यमानं गविदेवासो घृतमन्वविन्दन् इन्द्र एकग्गु सूर्य एकञ्जजानव्येनादे कग्गुस्वधयानिष्टतक्षुः एता अरेखन्ति हृदयात् समुद्राच्छतव्रजारिपुणानावचक्षे घृतस्य धारा अभिचाकशीमि हिरण्ययो अव्येतसो मध्य आसाम् सम्यक् स्रवन्ति सरितो नधेना अन्तर्हृदा मनसा पूयमानाः
एते अरेखन्त्युर्मयो घृतस्य मृगा इव क्षिपणोरीखमाणाः सिन्धोरिव प्राध्वनेषु घनासोऽब्बातप्रमियाः पतयन्ति जह्वाः घृतस्य धारा अरुखो नब्बाजी काष्ठाभिन्दन्नूर्मिभिः पिन्वमानाः अभिप्रवन्त समनेव जोखाः कल्याण्याः स्मयमानासो अग्निम् घृतस्य धाराः समिधो न सन्तता जुखाणो हर्जति जातवेदाः कन्या इव वहतु मे तवा उ अञ्जञ्जाना अभिचाकशीमि जत्र सोमः सूयते जत्र जज्ञो घृतस्य धारा अभितत्पवन्ते अभ्यरेखत सुष्टुतिं गव्यमाजिमस्मासु भद्राद्रवीणानि धत्त इमं जज्ञन्नयत देवतानो घृतस्य धारा मधुमत्पवन्ते धामन्ते विश्वं भुवनमधिश्रितमन्तः समुद्रे हृद्यन्तरायुखि अपामनीके समिथेज आभृतस्तमश्याम मधुमन्तन्त ऊर्मिम् पुनस्त्वादित्या रुद्राब्बसवाः समिन्धतां पुनर्ब्रह्माणोऽब्बसूनीथ जज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तु जजमानस्य कामाः पूर्णादर्भिपरापत सुपूर्णा पुनरापत वसनेव विकरीणावः इखमूर्जग्गू शतक्रतो वसोर्धारामन्त्राः सप्त ते अग्ने समिधाः सप्त जिह्वाः सप्त रेखयाः सप्त धाम प्रियाणि सप्त होत्राः सप्त धात्वा जजन्ति सप्त जोनिराप्रेणस्व घृते न स्वाहा शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिखमांश्च शुक्रश्च रेतपाश्चात्यगुहाः ईद्रें चान्याद्रें च सद्रें च प्रतिसद्रें च मितश्च सम्मितश्च सभराः रेतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयाः रेतजिच्च सत्यजिच्च सेनजिच्च सुखेणश्च अन्तिमित्रश्च दूरे अमित्रश्च गणाः ईदृक्षास एतादृक्षास ऊखुणाः सदृक्षासः प्रतिसदृक्षास एतन मितासश्च सम्मितासो नो अद्य सभरसो मरुतो जज्ञे अस्मिन् स्वतवांश्च प्रघासी च शान्तपनश्च गृहमेधी च क्रीडी च शाकी चोज्जेखी इन्द्रं दैवीर्विशो मरुतोऽनुवर्क्मानो भवन्यथेन्द्रं दैवीर्विशो मरुतोऽनुवर्क्मानो भवन् एवमिमं जजमानं दैवीश्च विशो मानुखीश्च नुवर्क्मानो भवन्तु
इमग्मुस्तनमूर्जस्वन्तन्धयापां प्रपीनमग्ने शरीरस्य मध्ये उत्सञ्जुखस्व मधुमन्तमर्बन् समुद्रियग्गुंसदनमा विशस्व घृतं मिमिक्षे घृतमस्य जो निर्घृते श्रितो घृतं वस्य धाम अनुख्वधमावहमादयस्व स्वाहा कृतं वृख भवक्षि हव्यम् भस्मधारणमन्त्रः त्र्यायुखञ्जमदग्नेः कश्यपस्य त्र्यायुखम् यद्देवे खुत्र्यायुखं तन्नो अस्तु त्र्यायुखम् बहिर्होममन्त्रः देवा गातु विदो गातुं वित्वा गातुमित मनसस्पत इमं देवयज्ञं स्वाहा बाते धाः अभिषेकमन्त्राः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वाहा शिवतमो रसस्तस्य भाजयते हनाः उशतीरिव मातराः तस्मा अरङ्गमामवोजस्यक्षयाय जिन्वथ आपो जनयथा च नः पुनन्तु मा पितराः सोम्यासाः पुनन्तु मा पितामहाः पुनन्तु प्रपिता महाः पवित्रेण शतायुखा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा विश्वमायुर्व्यष्णवै अग्न आयुगुखि पवस आसुवोर्जमिखञ्चनः आरे बाधस्वदुच्छूनाम् पुनन्तु मा देवजनाः पुनन्तु मनसा धियाः पुनन्तु विश्वा भूतानि जातवेदाः पुनीहि मा पवित्रेण पुनीहि मा शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुरनु जत्ते पवित्रमर्चिख्यग्ने विततमन्तरा ब्रह्म तेन पुनातु माम् पवमानः सो अद्यनः पवित्रेण विचरेखणिः जहापोता स पुनातु माम् उभाभ्यां देव सविताः पवित्रेण सवेन च मां पुनीहि विश्वताः वैश्वदेवी पुनति देव्यागाद्यस्या मीमा बभ्यस्तन्वो बीतपृष्ठाः तया मदन्ताः सधमादे खुब्बयगुस्याम पतयोरयीणाम् चित्पतिर्मा पुनातु वाक्पतिर्मा पुनातु देवो मा सविता पुनात्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य जत्कामाः पुनेतच्छकेयम् जा ओखधीः सोमराज्ञीर्बह्वीः शतविचक्षणाः तासामसित्वमुत्तमारङ्कामाय शग्गुंहृदे जा ओखधीः सोमराज्ञीर्विष्ठिताः पृथिवीमनु बृहस्पति प्रसूता अस्यै सन्दत्तवीर्यम्
पयाः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशाः सन्तु मह्यम् देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् सरस्वत्यै वाचो जन्तुर्जन्त्रिये दधामि बृहस्पतेष्ट्वा साम्राज्येनाभिषिञ्चाम्यसौ देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् सरस्वत्यै वाचो जन्तुर्जन्त्रेणाग्नेः साम्राज्येनाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अश्विनौर्भे खज्जेन तेजसे ब्रह्मवर्चसायाभिषिञ्चामि सरस्वत्यै भै खज्जेन वीर्यायान्नाद्यायाभिषिञ्चामीन्द्रस्येन्द्रियेण बलाय श्रियै जशसेभिषिञ्चामि विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रन्तन्न आसुव धामच्छदग्निरिन्द्रो ब्रह्मा देवो बृहस्पतिः सचेतसो विश्वे देवा यज्ञं प्रावन्तु नः शुभे त्वञ्जविष्ठदाशुखो नृंहे पाहि शृणुधिगिराः रक्षातोकमुतत्मना अन्नपतेन्नस्य नो देशजनमीवस्य सुखमिणाः प्रप्रदातारन्तारिख ऊर्जन्नो धेहि द्विपदे चतुःपदे द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि घृतावलोकनमन्त्रः रूपेण वो रूपमभियागान्तुथो वो विश्ववेदाभिभजतु रेतस्य पथा प्रेतचन्द्रदक्षिणाभिस्वाहा पश्यव्यन्तरिक्षञ्जतस्व सदस्यैः देवता मंत्राः।